धम्मा प्रतिबंधाभ्यां नमः। देवताभ्यो नमः, ग्रामदेवताभ्यो नमः, वासुदेवताभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमः। श्रवण महागणाधिपतये गणाधिपतये नमः। अक्षत लिया एवमक्षतं भूर्भुवस्वः सूर्यादिपञ्चदेवता यः एतानि पाद्यार्घाचमनीय स्नानकुण्डाचमनीयां सूर्यादिपञ्चदेवताभ्यो नमः। एतानि पाद्याग्नेयपर्गा सूर्यादिपञ्चदेवताभ्यो नमः। एतानि पाद्याग्नेयपर्गा सूर्यादिपञ्चदेवताभ्यो नमः। चंदन लेपनम एक मिनट, चंदन की बटिया। नहीं क्षमता कोई बात नहीं, हो गई। इदं चन्दनं लेपनं सूर्यार्पणदेवस्वपुष्पं सूर्यार्पणदेवताभ्यो नमः। इदं चन्दनं पुष्पं सूर्यार्पणदेवताभ्यो नमः। इदं चन्दनं पुष्पं सूर्यार्पणदेवताभ्यो नमः। इदं पुष्पं सूर्यार्पणदेवताभ्यो नमः। एतानि गन्धपुष्प धूपदीपताम्बूलतावागणैर्वीर्यान् सूर्यार्पणदेवताभ्यो नमः। इदं आत्मनीयं सूर्यार्पणदेवताभ्यो नमः। एकः फुलक एक पुष्पांजलि सूर्यार्पणदेवताभ्यो नमः। ज्योतिर्या भगवान विष्णु यः गच्छतु सजगृह तिष्ठ। जल्लिया एतानि पाद्यादीने भगवते श्रीविष्णवे नमः। एतानि पाद्यादीने भगवते श्रीविष्णवे नमः। एतानि पाद्यादीने भगवते श्रीविष्णवे नमः। चंदन चंदन इदं चन्दनं लेपनं भगवते श्रीविष्णवे नमः। इदं चन्दनं लेपनं भगवते श्रीविष्णवे नमः। इदं लेपनं भगवते श्रीविष्णवे नमः। तुलसी इदं तुलसीपत्रं भगवते श्रीविष्णवे नमः। इदं तुलसीपत्रं भगवते श्रीविष्णवे नमः। इदं तुलसीपत्रं भगवते श्रीविष्णवे नमः। जल्य एतानि गन्धपुष्पधूपदीपताम्बूलतावाग्नैवेद्यानि भगवते श्रीविष्णवे नमः। इदं आत्मनीयं भगवते श्रीविष्णवे नमः। फुल्ललिया एक पुष्पांजलि भगवते श्रीविष्णवे नमः। ज्योतिर्लिया यानी जल हाथ में पैसा नहीं ना काश्यप गोत्राय अपनाम लिया दिव्या सकल कामना सिद्ध्यर्थम श्री भगवती दुर्गा सप्तम महाकालरात्रि अष्टम महागौरी पूजन अहं करिष्ये। अक्षप्रिय प्रसादिष्ठितिष्ठ एतानि पाद्यादीनि एतानि पाद्यादीनि दुर्गा कलशाधिष्ठित गणेशाय नमः। एतानि पाद्यादीनि दुर्गा कलशाधिष्ठित गणेशाय नमः। एतानि पाद्यादीनि दुर्गा कलशाधिष्ठित गणेशाय नमः। फूल में चंदन इदं चंदनं सपुष्पं कलशाधिष्ठित गणेशाय नमः। इदं चंदनं सपुष्पं कलशाधिष्ठित गणेशाय नमः। इदं चंदनं सपुष्पं कलशाधिष्ठित गणेशाय नमः। जलदेव एतानि गन्धपुष्पधूपदीपताम्बूलताभागनानाविधि नैवेद्यानि कलशाधिष्ठित गणेशाय नमः। जलिदमाचमनीयं कलशाधिष्ठित गणेशाय नमः। एकफुल्लकं विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय यज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। एक पुष्पांजलि श्री ब्रह्मादि स्नान कलश गणेशाय देवताभ्यो नमः। नमस्करोमि। जल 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 एतानि पाद्यादीनि दुर्गा भगवते दुर्गादेव्ये नमः। एतानि पाद्यादीनि दुर्गा भगवते दुर्गादेव्ये नमः। एतानि पाद्यादीनि दुर्गा भगवते दुर्गादेव्ये नमः। फूल चंदन इदं चंदनं सपुष्पं भगवते दुर्गादेव्ये नमः। इदं चंदनं सपुष्पं भगवते दुर्गादेव्ये नमः। इदं चंदनं सपुष्पं भगवते दुर्गादेव्ये नमः। सिंदूर। जलपस्ति। इदं सिन्दूराभरणं भगवते दुर्गादेव्यै नमः। इदं सिन्दूराभरणं भगवते दुर्गादेव्यै नमः। इदं सिन्दूराभरणं भगवते दुर्गादेव्यै नमः। इदं पुष्पं भगवते दुर्गादेव्यै नमः। इदं पुष्पं भगवते दुर्गादेव्यै नमः। इदं पुष्पं भगवते दुर्गादेव्यै नमः। जल्दीय एतानि गन्धपुष्पधूपदीपताम्बूल तथा भागनैवेद्यानि भगवते दुर्गादेव्यै नमः। इदं आचमनीयं भगवते दुर्गादेव्यै नमः। एकटा फूल लऽ कऽ देवी प्रपन्नार्ध्याय प्रसीद प्रसीद मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमेश्वरी देवी चराचरस्य। एकपुष्पाञ्जलिः भगवते दुर्गादेव्यै नमः। जल्दीय एतानि पाद्यादिने प्रदा श्रीलक्ष्मी गणेशाय नमः। एतानि पाद्यादिने प्रदा लक्ष्मी गणेशाय नमः। एतानि पाद्यादिने प्रदा लक्ष्मी गणेशाय नमः। फूलचानन्दं चन्दनं सपुष्पं लक्ष्मी गणेशाय नमः। इदं चन्दनं पुष्पं लक्ष्मी गणेशाय नमः। इदं चन्दनं पुष्पं लक्ष्मी गणेशाय नमः। इदं चन्दनं पुष्पं लक्ष्मी गणेशाय नमः। इदं सुन्दराभरणं लक्ष्मी गणेशाय नमः। इदं सुन्दराभरणं लक्ष्मी गणेशाय नमः। इदं सुन्दराभरणं लक्ष्मी गणेशाय नमः। एतानि गन्धपुष्पधूपदीप ताम्बूल तथा वाग्देवीज्ञान लक्ष्मी गणेशाय नमः। इदं आचमनीयं लक्ष्मी गणेशाय नमः। एकटा फूल लऽ लिअ। ॐ गजाननं गणाधिसेवितं कपिलफलचारुभक्षणं नमामि गणेश्वरपादपङ्कजम्। एकपुष्पाञ्जलिः श्रीलक्ष्मी गणेशाय नमः।